श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। हरिः ॐ। ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मायप्राणापानौ जन्नमे छित्रं चक्षुखो हृदयस्य मनसो वा तित्रणं बृहस्पतिं मे तद्ददातु सन्नो भवतु भुवनस्य स्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कयानश्चित्रा आभुवदूति सदा व्रतः सखा कया सचष्ठया व्रता कस्त्वा सत्यो मदानामगङ्गहिष्टो मत्सधन्धसः दृढाचेदारुजे वसु अभिखुणः सखीनामविता चारित्रणां शतं भवास्युतिभिः कया त्वन्न ऊत्याभिप्रमन्दसि प्रखन्न कया स्तोत्रव्या आभर इन्दरो वसवस्या राजति सन्नो अस्तु द्विपदे सञ्चाथुपदे सन्नो मित्रः संवरुणः सन्नो भवत्वर्चमा सन्न इन्दरो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कानिक्रधद्देवः पर्जन्यो अविवारेखतु आहानिसंभवन्तो नः सगुङ्गरात्तरीः परातिधीयताम् सन्न इन्दराग्नी भवता मवोभिः सन्न इन्दरा वरुणा रातहविया सन्न इन्दरा पूखणा वाजसातौ समिन्दरा सोमाशुविता यसञ्जोः सन्नो देवीराविष्टाय आपो भवन्तु पीताये सञ्जोराभिस्रवन्तु नः श्योना पृथ्वीनो भवा नक्षरा निवेशनी जच्छानः सर्मसप्रथाः आबोहिष्टामयो भुवस्तान ऊर्जे ददातन महेरणाय चक्षसे जो वः शिवतमो रासस्तस्या भाजायते हनः उशतीरिव मातरः तस्मा अरङ्गमामभोजस्या छायाय जिन्वथ आपो जन यथा चनः द्यौहौ शान्तिरन्तरिक्षगुङ्गशान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः
शान्तिः वनस्पतयः शान्तिर्वृषवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुङ्गशान्तिः शान्तिरेव शान्तिः सामा शान्तरेधि द्रते द्रगुङ्गहमा मित्रस्यामा चक्षुखा सर्वाणि भूता निशामीच्छन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूता निशामीक्षे मित्रस्य चक्षुखा समीक्षामहे द्रते द्रगुङ्गहमा ज्योक्ते सन्द्रसि जीव्यासन् ज्योक्ते सन्द्रसि जीव्यासम् नामस्ते हरसेषु चीखे नामस्ते अस्त्वच्चीखे अन्यांस्ते अस्मत्तपन्तु हे तयाः पावको अस्मव्यग्गुङ्ग शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्थान इत्नावे नमस्ते भगवन्नस्तु जतः स्वाहा समीहासे जातो यतः समीहासे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखदयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्समान् द्वेष्टिजं च वयन्तु खुमाः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रामुच्चरत पश्येम शरदः सतञ्जीवेम शरदः शतगुङ्गशृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात ओ